नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे समेषां स्वागतम् अस्ति। अद्य 3+100तमः पाठः 3+200तमः पाठः प्रारभ्यते। विगते पाठे श्वञ्ज परिष्वङ्गे इति धातोः रूपाणि सर्वेषु लकारेषु साधयित्वा निगदितानि। ततः अग्रे अद्य हद पुरुषोत्सर्गे इत्यारभ्य धातूनां रूपाणि निगदितुं प्रयत्यते। हद धातुः वर्तते पुरुषोत्सर्गे मलत्यागे अर्थे। आत्मनेपदी वर्तते। अयं धातुः अनिट् वर्तते। अनिट्कारिकासु पाठोऽस्ति। दान्तेषु अद क्षुद खिद छिद तुदनुदः पद्यभिद विद्यतिर्विनद शद शदी स्विद्यति स्कंदि हदि। दान्तेषु अन्तिमः अयं धातुः। तेन लुडादिषु लकारेषु इडागमो न भविष्यति। लिटि तो क्रादिनियमेन भविष्यति। रूपाणि लटि लकारे हदते हदेते हदन्ते हदसे हदेथे हदद्वे हदे हदावहे हदामहे। लिटि जहदे जहदाते जहदिरे जहदिशे जहदाते जहदिद्वे जहदि जहदे जहदि वहे जहदि महे। लुटि धातोः अनिट्कत्वात् हत्ता हत्तारौ हत्तारः हत्तासे हत्तासाथे हत्ताद्वे हत्ताहे हत्तास्महे हत्तास्महे। लिटि हत्स्यते हत्स्येते हत्स्यन्ते हत्स्यसे हत्स्येथे हत्स्यद्वे हत्स्ये हत्स्यावहे हत्स्यामहे। लोटि हदतां हदेतां हदन्तां हदस्व हदेतां हदध्वं हदै हदावहै हदामहै। लङि अहदत अहदेतां अहदन्त अहदथाः अहदेतां अहदध्वं अहदे अहदावहि अहदामहि। विधिलिङि हदेत हदेयातां हदेरन् हदेथाः हदेयाथां हदेध्वं हदेय हदेवहि हदेमहि। आशीर्लिङि हत्सिष्ट हत्सियास्तां हत्सिरन् हत्सिष्ठाः हत्सियास्तां हत्सिध्वं हत्सिय हत्सिवहि हत्सिमहि। लुङि अहत्त अहत्सातां अहत्सत अहत्थाः अहत्सातां अहध्वं अहत्सि अहत्स्वहि अहत्स्महि। लृङि अहत्स्यत अहत्स्येतां अहत्स्यन्त अहत्स्यथाः अहत्स्येतां अहत्स्यध्वं अहत्स्ये अहत्स्यावहि अहत्स्यामहि। अत्र ग्रन्थे केषुचित् लकारेषु एकैकं रूपं निर्दिष्टम् अस्ति। यथा हदते लटि जहदे लिटि हत्ता लुटि हत्स्यते लिटि हदेत। विधिलिङि हत्सिष्ट आशीर्लिङि अहत्त लुङि। एते अष्टौ आत्मनेपदिनः धातवः गताः। गुपगोपने इत्यारभ्य हद पुरुषोत्सर्गे इति पर्यन्तम्। अग्रे परस्मैपदिनः धातवः आयान्ति। उल्लिखितम् अथ परस्मैपदिनः। अग्रे कथ्यमानाः ये धातवः ते परस्मैपदिनः सन्ति। कृतनिवासे इत्येतत् पर्यन्तम्। तत्र इक्ष्विदा अव्यक्ते शब्दे इक्ष्विदा इति धातुः वर्तते अव्यक्ते
अस्पष्टे शब्दे अर्थे तत्र हि इत्संज्ञकः अन्ते आकारः इत्संज्ञकः आदिरी टुडुबः इत्यनेन हि स इत्संज्ञा उपदेशे जनुनाशिक इत इत्यनेन आकारस्य इत्संज्ञा इत्संज्ञायां लोपे सति क्ष्विद धातुः भवति केषुचित् ग्रन्थेषु श्विद इत्यपि वर्तते ईश्विदा पाठभेदो वर्तते अत्र वर्तते ईक्ष्विदा केषुचित् प्रकाशनेषु ईश्विदा इत्यपि वर्तते यदि ईक्ष्विदा अस्ति तर्हि क्ष्विद धातोः रूपाणि वक्तव्यानि परस्मैपदी धातुरस्ति उपधायाम् इकारः अस्ति तस्य गुणो भवति तर्हि रूपाणि भवन्ति लटि क्ष्वेदति क्ष्वेदतः क्ष्वेदन्ति क्ष्वेदसि क्ष्वेदथः क्ष्वेदथ क्ष्वेदामि क्ष्वेदावः क्ष्वेदामः यदि श्विद वर्तते तर्हि शोपदेशः धातुः अस्ति धात्वादेः शः सः इति मूर्धन्यस्य दन्त्यः भविष्यति तस्य रूपाणि भवन्ति स्वेदति स्वेदतः स्वेदन्ति स्वेदसि स्वेदथः स्वेदथ स्वेदामि स्वेदावः स्वेदामः लिटि क्ष्विद धातोः रूपाणि क्ष्विद धातोः लिटि परे द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिशेषे ककारः शिष्यते अन्ये हलः लुप्यन्ते ककारस्य कुहोश्चु इच्युत्वेन चकारे चकारस्य अभ्यासे चर्च इति चर्त्वेन चकारे रूपाणि भवन्ति चिक्ष्वीद्य चिक्ष्वेद चिक्ष्वेद चिक्ष्विदतुः चिक्ष्विदुः चिक्ष्वेदिथ चिक्ष्विदथुः चिक्ष्विद चिक्ष्वेद चिक्ष्विदिव चिक्ष्विदिम यदि स्विद धातुः अस्ति तर्हि सिष्वेद सिष्विदतुः सिष्विदुः सिष्वेदिथ सिष्विदथुः सिष्विद सिष्वेद सिष्विदिव सिष्विदिम अभ्यासात् परस्य सकारस्य षत्वं भवति आदेश प्रत्यययोः इत्यनेन आदेश रूप सकारतया इणः इकारात् परतया च अग्रे लुटि लकारे क्ष्विद धातोः क्ष्वेदिता क्ष्वेदितारौ क्ष्वेदितारः क्ष्वेदितासि क्ष्वेदितास्थः क्ष्वेदितास्थ क्ष्वेदितास्मि क्ष्वेदितास्वः क्ष्वेदितास्मः पाठभेदे स्वेद धातोः स्वेदिता स्वेदितारौ स्वेदितारः स्वेदितासि स्वेदितास्थः स्वेदितास्थः स्वेदितास्मि स्वेदितास्वः स्वेदितास्मः दृटि लकारे क्षुद् धातोः क्ष्वेदिष्यति क्ष्वेदिष्यतः क्ष्वेदिष्यन्ति क्ष्वेदिष्यसि क्ष्वेदिष्यथ क्ष्वेदिष्यथ क्ष्वेदिष्यामि क्ष्वेदिष्यावः क्ष्वेदिष्यामः स्विद धातोः स्वेदिष्यति स्वेदिष्यतः स्वेदिष्यन्ति स्वेदिष्यसि स्वेदिष्यथ स्वेदिष्यथ स्वेदिष्यामि स्वेदिष्यावः स्वेदिष्यामः लोटि क्ष्विद धातोः क्ष्वेदतु क्ष्वेदतात् क्ष्वेदतां क्ष्वेदन्तु क्ष्वेद क्ष्वेदतात् क्ष्वेदतं क्ष्वेदत क्ष्वेदानि क्ष्वेदाव क्ष्वेदाम स्वेद धातोः स्वेदतु स्वेदतात् स्वेदतां स्वेदन्तु स्वेद स्वेदतात् स्वेदतं स्वेदत स्वेदानि स्वेदाव स्वेदाम लङि लकारे क्षुद् धातोः अक्ष्वेदत् अक्ष्वेदताम् अक्ष्वेदन् अक्ष्वेदः अक्ष्वेदतम् अक्ष्वेदत अक्ष्वेदम् अक्ष्वेदाव अक्ष्वेदाम स्विद धातोः अस्वेदत् अस्वेदताम् अस्वेदन् अस्वेदः अस्वेदतम् अस्वेदत अस्वेदम् अस्वेदाव अस्वेदाम विधिलिंगि क्षुद् धातोः
क्ष्वेदेत क्ष्वेदेताम क्ष्वेदेयुः क्ष्वेदेः रन नहीं क्ष्वेदेयुः क्ष्वेदेत क्ष्वेदेताम क्ष्वेदेयुः क्ष्वेदेः क्ष्वेदेतम क्ष्वेदेता क्ष्वेदेयम क्ष्वेदेव क्ष्वेदेम स्वेद धातोः स्वेदेत स्वेदेताम स्वेदेयुः स्वेदेः स्वेदेतम स्वेदेता स्वेदेयम स्वेदेव स्वेदेम आशीर्लिंगी क्ष्विद धातोः क्ष्विद्यात् क्ष्विद्यास्तां क्ष्विद्यासु क्ष्विद्याः क्ष्विद्यास्तं क्ष्विद्यास्ता क्ष्विद्यासं क्ष्विद्यास्व क्ष्विद्यास्मा स्विद् धातोः स्विद्यात् स्विद्यास्तां स्विद्यासु स्विद्वा स्विद्याः स्विद्यास्तं स्विद्यास्ता स्विद्यासं स्विद्यास्व स्विद्यास्मा लुङि अक्ष्वेदीत अक्ष्वेदिष्टाम अक्ष्वेदिषु अक्ष्वेदीः अक्ष्वेदिष्टम अक्ष्वेदिष्टा अक्ष्वेदिशम अक्ष्वेदिष्व अक्ष्वेदिष्मा स्विद् धातोः अस्वेदीत अस्वेदिष्टाम अस्वेदिषु अस्वेदीः अस्वेदिष्टम अस्वेदिष्टा अस्वेदिशम अस्वेदिष्व अस्वेदिष्मा लृङि लकारे क्ष्विद् धातोः अक्ष्वेदिष्यत् अक्ष्वेदिष्यताम् अक्ष्वेदिष्यन् अक्ष्वेदिष्यः अक्ष्वेदिष्यतम् अक्ष्वेदिष्यत अक्ष्वेदिष्यम् अक्ष्वेदिष्याव अक्ष्वेदिष्यामा स्विद् धातोः अस्वेदिष्यत् अस्वेदिष्यताम् अस्वेदिष्यन् अस्वेदिष्यः अस्वेदिष्यतम् अस्वेदिष्यत अस्वेदिष्यम् अस्वेदिष्याव अस्वेदिष्यामा क्ष्विद धातोः मतान्तरे च पाठभेदेन स्विद धातोः रूपाणि उक्तानि ततः अग्रे स्कन्दिर् गतिशोषणयोः इत्यारभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। गतौ अर्थे शोषणे च अर्थे स्कन्दिर् इति धातुः वर्तते अयम् इरित् वर्तते अन्ते इर् इति वर्णसमुदायस्य इर इत्संज्ञा वाच्या इति वार्तिकेन इत्संज्ञा भवति लोपो भवति स्कन्द इति धातुः अवशिष्यते अस्मादेव धातोः निष्पन्नः शब्दः वर्तते भगवतः कार्तिकेयस्य नाम स्कन्दः स्कन्दस्य मातुः पयसां रसज्ञः कालिदासीये रघुवंश महाकाव्ये अस्य स्कंद धातोः रूपाणि उच्यन्ते। इरः इत्संज्ञा वर्तते लुङि लकारे इरितो वा इति सूत्रेण चिलेः स्थाने अंगादेशार्थम अंगपक्षे एकविधं रूपं भवति अंगादेशाभाव पक्षे सिजादेशे द्वितीय विधं रूपं भवति भवतु। लटि लकारे रूपाणि स्कन्दति स्कन्दतः स्कन्दन्ति स्कन्दसि स्कन्दथः स्कन्दथ स्कन्दामि स्कन्दावः स्कन्दामः। लिटि धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायां हलादिशेषे हलादिशेषं बाधित्वा शरपूर्वाः खयः इति सूत्रेण खय ककारः अवशिष्यते सकारः नकारः दकारश्च एते त्रयो वर्णाः हलः लुप्यन्ते। तेन हलादिशेषे कृते कस्कन्द ककारस्य कुहोश्चुः इति चुत्वे च स्कन्द चकारस्य अभ्यासे चर्च इति चर्त्वे चकार एव रूपाणि भवन्ति च स्कन्द च स्कन्दतुः च स्कन्धुः। मध्यम पुरुषैक वचने सिपः थलि थलः
इडागमस्य प्राप्तस्य एका च उपदेशेनुदात्तात् इति निषेधो भवति। पुनः क्रादिनियमेन इडागमः प्राप्नोति तस्यापि निषेधो भवति येन उपदेशे त्वतः इति सूत्रेण। हेतुः अयं धातुः अकारवान् वर्तते, ककारोत्तरम् अकारः अस्ति। तं निषेधम् अपि बाधित्वा भारद्वाज नियमेन ऋडितो भारद्वाजस्य इति सूत्रेण विकल्पेन इडागमो भवति। इडागम पक्षे चस्कन्दिथ, इडागमाभावे चस्कन्थ, नकारस्य चर्त्वेन तकारो भवति। अग्रे चस्कन्दथुः, चस्कन्द, चस्कन्द, चस्कन्दिव, चस्कन्दिम, वमयोः क्रादिनियमेन नित्यम् इडागमो भवति। अयं धातुः अनिट् वर्तते, अनिट् कारिकासु पाठो वर्तते। अद क्षुद खेद छेद तुद निदः नुदः पद्य भिद विद्यतिर्विनद शद शदि स्विद्यति स्कन्दी हदि। पूर्वं हद धातुः आगतः, सोऽपि अनिट्, अयं स्कन्द धातुः, अयमपि अनिट्। अतः लुटि रूपाणि भवन्ति स्कन्ता, स्कन्तारौ, स्कन्तारः, स्कन्तासि, स्कन्तास्थः, स्कन्तास्थ, स्कन्तास्मि, स्कन्तास्वः, स्कन्तास्मः। लृटि स्कन्त्स्यति, स्कन्त्स्यतः, स्कन्त्स्यन्ति, स्कन्त्स्यसि, स्कन्त्स्यथः, स्कन्त्स्यथ, स्कन्त्स्यामि, स्कन्त्स्यावः, स्कन्त्स्यामः। लोटि स्कन्दतु, स्कन्दतात्, स्कन्दतां, स्कन्दन्तु, स्कन्द, स्कन्दतात्, स्कन्दतं, स्कन्दत, स्कन्दानि, स्कन्दाव, स्कन्दाम। लङि अस्कन्दत्, अस्कन्दताम्, अस्कन्दन्, अस्कन्दः, अस्कन्दतम्, अस्कन्दत, अस्कन्दम्, अस्कन्दाव, अस्कन्दाम। विधिलिंगि स्कन्देत्, स्कन्देतां, स्कन्देयुः, स्कन्देः, स्कन्देतं, स्कन्देत, स्कन्देयं, स्कन्देव, स्कन्देम। आशीर्लिंगि यासुटः कित्वात् धातोः नकारस्य लोपो भवति। अनिदितां हल उपधायाः किङिति इति सूत्रेण नकार लोपे रूपाणि भवन्ति स्कद्यात्, स्कद्यास्तां, स्कद्यासु, स्कद्याः, स्कद्यास्तं, स्कद्यास्त, स्कद्यासं, स्कद्यास्व, स्कद्यास्म। लुङि धातोः इरित्वात्, इरितो वा इति सूत्रेण चलेः सिजादेशं बाधित्वा विकल्पेन अङ्गादेशो भवति। इरितो वा इति सूत्रेण अङ्गादेशे कृते अङ्गहङ्गित्वात् तस्मिन् परे नकारस्य अनिदितां हल उपधायाः किङिति इति सूत्रेण लोपो भवति। नकार लोपे रूपाणि भवन्ति लुङि अस्कदत्, अस्कदताम्, अस्कदन्, अस्कदः, अस्कदतम्, अस्कदत, अस्कदम्, अस्कदाव, अस्कदाम। अङ्गादेशाभाव पक्षे सिजादेशो भवति। सिचि स्कन्द धातोः अकारस्य हलन्त लक्षणा वृद्धिर्भवति। बद ब्रज हलन्तस्य च इति सूत्रेण तेन रूपाणि भवन्ति अस्कान्त्सीत्, अस्कान्ताम्, अस्कान्त्सु, अस्कान्त्सीः, अस्कान्तम्, अस्कान्त, अस्कान्त्सम्, अस्कान्त्स्व, अस्कान्त्स्म। लृङि अस्कन्त्स्यत्, अस्कन्त्स्यताम्, अस्कन्त्स्यन्, अस्कन्त्स्यः, अस्कन्त्स्यतम्, अस्कन्त्स्यत, अस्कन्त्स्यम्, अस्कन्त्स्याव, अस्कन्त्स्याम। एतानि रूपाणि स्कन्द धातोः उक्तानि। कानिचन रूपाणि अत्र ग्रन्थकारेण लिखितानि यथा चस्कन्दिथ, चस्कन्थ। लिटि लकारे मध्यम पुरुषैक वचने भारद्वाज नियमेन इड् विकल्पं दर्शयितुं। स्कन्ता लुटि लकारे धातोः अनिट्त्वं दर्शयितुं।
स्कन्त्स्यति लिटि लकारे न लोपः स्कद्यात् आशीर्लिङि धातोः नकारस्य अनुजिताम् इति सूत्रेण न लोपं दर्शयति। इरित्वात् अंगवा लुङि लकारे इरितो वा इति सूत्रेण विकल्पेन अंगादेशो दर्शितः। अंग पक्षे नकार लोपे अस्कदत् इति रूपम्। अस्कान्त सीत अंगादेशा भाव पक्षे चलेह सिजादेशे हलंत लक्षणायां वृद्धौ रूपाणि भवन्ति अस्कान्त सीत अस्कान्ताम अस्कान्त्सु इत्यादि। अग्रे सूत्रमागच्छति। सूत्रमस्ति वेह स्कन्देरनिष्ठायाम् षत्वं वा स्यात्। षत्व विधानार्थम इदं सूत्रं वर्तते। अपदान्तस्य मूर्धन्यः इति सूत्रात् पदद्वयमपि अनुवर्तनीयम्। अपदान्तस्य इत्यपि मूर्धन्यः इत्यपि। मूर्धन्यः इत्युक्ते सकारस्य स्थाने मूर्धन्यः कः भवति? षकारः। सः इत्यस्य स्थानिनः सकारस्य अनुवृत्तिरस्ति सहेह साडः सः इति सूत्रात्। सः इति षष्ठ्यन्तं पदम्। अतः सः अर्थात सस्य स्थाने मूर्धन्यः अर्थात षकारः आदेशो भवति। किंच विकल्पेन भवति तो वा इति पदमपि अनुवृत्तमस्ति। शिवादीनां वाड् व्यवायेपि इति सूत्रात् वा इति पदम् अनुवृत्तम्। कस्य भवति षत्वं? तो वेः स्कन्देः। वेः इत्यत्र पंचम्य एकवचनं वर्तते, स्कन्देः इत्यत्र षष्ठी एकवचनं वर्तते। वेः अर्थात वेः उपसर्गात् परस्य, स्कन्देः अर्थात स्कन्द धातोः अवयवस्य सकारस्य। पूर्वं विहि उपसर्गः परो भवेत्, ततः परं स्कन्द धातुर्भवेत्, तदा स्कन्द धातोः अवयवस्य सकारस्य षत्वं मूर्धन्यादेशो भवति विकल्पेन। किंतु अनिष्ठायां निष्ठासंज्ञके प्रत्यये परे सति न भवति। अत्र ग्रंथकारेण उच्यते कृत्ये वेदम। कृति एव इदम। इदम सूत्रम कृति प्रत्यये परतः एव प्रवर्तते, न तु तिङि। तिङन्ते पदे वेः परतः सति सकारस्य षत्वं न भवति। कथं न भवति तिङन्ते पदे? उच्यते अनिष्ठायाम् इति पर्युदासात्। सूत्रे अनिष्ठायाम् इति उक्तम्। अनिष्ठायाम् इत्यस्य अर्थः कः? निष्ठा भिन्ने निष्ठा सदृशे प्रत्यये परतः। निष्ठायाः सादृश्यं किम्? निष्ठा वर्तते कृत् प्रत्ययः, अतः निष्ठा सादृश्यं कृत्वेन ग्राह्यम्। अतः अर्थो भवति निष्ठा भिन्ने निष्ठा सदृशे कृति प्रत्यये परतः। अतएव उक्तं कृत्ये वेदम। कृति प्रत्यये कृदन्ते कृदंत प्रकृति के पदे एव इदं षत्वं प्रवर्तते, न तु तिङन्ते पदे। कृदन्तेपि निष्ठायां न भवति। निष्ठा संज्ञकौ प्रत्ययौ स्तः अक्तक्तवतु। तयोः प्रत्यययोः निष्ठा संज्ञा वर्तते तक्तवतु निष्ठा इति सूत्रेण। अतः क्तान्ते क्तवत्वन्ते च षत्वं न भवति। अनिष्ठायाम् इति पर्युदासात् निष्ठा सदृशे प्रत्यये कृति एव भवति, तिङि न भवति। तथैव उदाहृतम्। अत्र किम् उदाहृतं? विष्कन्ता विस्कन्ता। एतयोः रूपयोः विकल्पेन षत्वं प्रवर्तते। यतो हि अत्र निष्ठा भिन्नः निष्ठा सदृशः कृत् प्रत्ययः वर्तते। कः? त्रिच। त्रिच अत्र कृत् वर्तते। इदं रूपं लुटि लकारे
तिङन्तस्य नास्ति। लुटि अपि प्रथमपुरुषैकवचने स्कन्ता इति प्रयोगो भवति। यदि सः प्रयुज्यते तर्हि तत्र षत्वं न प्रवर्तते। वे स्कन्देरनिष्ठायाम् इति सूत्रेण लुटि लकारे विस्कन्ता इति प्रयोगे षत्वं न भवति। यतोहि इदं सूत्रं निष्ठा संज्ञक भिन्न कृत प्रत्यये परतः एव प्रवर्तते, न तु तिङि प्रत्यये इति व्याख्यातम्। अतः अत्र स्कन्ता इति रूपे त्रिच् प्रत्ययः ग्राह्यः। स्कन्ता स्कन्तारौ स्कन्तारः प्रथमायां विभक्तौ त्रिषु वचनेषु प्रयोगः। तत्र वि इत्युपसर्गयोगे वेह स्कन्देरनिष्ठायाम् इति सूत्रेण वेह परस्य स्कन्धधातोः सकारस्य दन्तस्य स्थाने मूर्धन्यादेशो भवति विकल्पेन। मूर्धन्यादेशे कृते विष्कन्ता इति रूपं, मूर्धन्यादेशाभावे विस्कन्ता इत्यपि रूपं, रूपद्वयं भवति। निष्ठायां तु विस्कन्नः, निष्ठायां प्रत्यये परतः न भवति षत्वं, तेन स्कन्नः इत्यत्र स्कन्धधातोः क्तौ प्रत्यये क्तौ प्रत्ययस्य कित्वात् धातोः नकारस्य अनिदिताम् इति लोपे स्कद न रदाभ्यां निष्ठा तो न पूर्वस्य च दः इति सूत्रेण दकारात् परस्य निष्ठा तकारस्य नत्वं दकारस्यापि नत्वं भवति। तेन रूपं भवति स्कन्न। तस्मात् धातोः तस्मात् स्कन्न इति कृदन्त प्रातिपदिकात् सौ स्कन्नः इति पदं भवति। तत्र वि इत्युपसर्गयोगे विस्कन्नः इति भवति। अत्र वेह परः स्कन्द धातुः वर्तते, परन्तु प्रत्ययः कः अस्ति? निष्ठासंज्ञकः क्तः प्रत्ययः। तस्मिन् परे अनिष्ठायाम् इति पर्युदासात् न भवति षत्वम्। अतः एक एव रूपं विस्कन्नः इति। यथा लुटि लकारे विस्कन्ता इत्यत्र न भवति, तथैव अक्तौ प्रत्यये विस्कन्नः इत्यत्रापि न भवति। अतएव उक्तं निष्ठायां तु विस्कन्नः। अग्रे सूत्रमस्ति परेश्च। अस्मिन् सूत्रे वेह स्कन्देरनिष्ठायाम् इति सूत्रात् स्कन्देः इति पदम् अनुवर्तनीयं, न तु वेह इति पदं नापि अनिष्ठायाम् इति पदम्। अतः परेश्च इति सूत्रस्य अर्थो भवति अस्मात् परस्य स्कन्देः सस्य शो वा। सस्य इति अर्थः सहेः साडः सः इति सूत्रात् सः इति षष्ठ्यन्तस्य पदस्य अनुवृत्त्या, शः इति अर्थः औपदान्तस्य मूर्धन्यः इत्यस्य अनुवृत्त्या, वा इति अर्थः शिवादीनां वाड् व्यवायेपि इति सूत्रात् वा इति पदस्य अनुवृत्त्या। सूत्रम् अस्ति परेश्च। अत्र परेः इति पंचम्यन्तम् एकवचनं च इति अव्ययम्। अतः सूत्रस्य अर्थो जायते अस्मात् परस्य स्कन्देः सस्य शो वा स्यात्। अस्मात् अर्थात् परि इति उपसर्गात् परस्य, स्कन्देः स्कन्धधातोः सस्य सकारस्य स्थाने शः मूर्धन्यादेशो भवति विकल्पेन। अत्र प्रश्नः उपस्थापयितुं शक्यते यत् परेश्च इति पृथक् सूत्रकरणं किमर्थम्? पूर्वसूत्रे एव परि इत्युपसर्गस्यापि पाठो विधेयः। विपराभ्यां स्कन्देरनिष्ठायाम् इति सूत्रं कार्यम्। एकेनैव सूत्रेण सिद्धम् अस्ति वेह परस्यापि परेः परस्यापि स्कन्देः सकारस्य षत्वं विकल्पेन भवति। पृथक् सूत्रकरणं किमर्थं? तत्र यत् प्रयोजनं तदुच्यते योग विभागात् अनिष्ठायाम् इति न संबध्यते। योग विभाग करणस्य प्रयोजनम् अस्ति, पृथक् सूत्रकरणस्य प्रयोजनम् अस्ति। किम्? अत्र अस्मिन् सूत्रे परेश्च इति सूत्रे अनिष्ठायाम् इत्यस्य सम्बन्धो नास्ति। तेन अनेन सूत्रेण निष्ठायां प्रत्यये परे अपि भवति षत्वं विकल्पेन, किञ्च तिङि अपि भवति।
तिङन्तेऽपि पदे भवति विकल्पेन। तिङन्तेऽपि कृदन्तेऽपि सर्वेषु कृदन्तेषु षत्वं विकल्पेन विधातुम् इदं पृथक् सूत्रं कृतं। तदनुसारम् उच्यते। उदाहरणं परिष्कन्दति परिस्कन्दति स्कन्दति इति तिङन्ते पदे अपि परि इति उपसर्गात् परस्य सकारस्य षत्वं विकल्पेन विहितं रूपद्वयं षत्वपक्षे परिष्कन्दति सत्वाभावे परिस्कन्दति। एवमेव निष्ठायां प्रत्यये अपि रूपद्वयं परिष्कर्णः परिस्कन्नः स्कन्नः इति निष्ठा प्रत्ययान्तं तत्र परि इति उपसर्गयोगे तस्मात् परस्य धातोः सकारस्य षत्वं विकल्पेन विहितं। षत्वपक्षे अट्कुप्पाङ्नुं व्यवायेपि इत्यनेन पूर्वनकारस्य धातुनकारस्य अणत्वे ततः परस्य नकारस्य ष्टुत्वेन अणकारादेशे परिष्कर्णः इति रूपम्। षत्वाभावपक्षे तु परिस्कन्नः इत्येव। एवं रूपद्वयं सिद्धम्। एवं प्रकारेण परि इति उपसर्गात् परस्य स्कन्देः सकारस्य सर्वत्र षत्वं विकल्पेन भवति तिङन्तेषु अपि सर्वेषु कृदन्तेषु अपि। अतः एव लिखितं षत्वपक्षे णत्वं। यदा षत्वं तदा स्कन्धधातोः नकारस्य अट्कुब्बाङ्नुं व्यवायेपि इति णत्वं। तद्योगे प्रत्ययस्य नकारस्य ष्टुत्वेन णत्वं भवति। अत्र एका पंक्तिरपि वर्तते अग्रे शङ्कासमाधानरूपेण। तस्याः पंक्तेः व्याख्याने कश्चन कालः अपेक्ष्यते। अतः मन्ये समयाभावात् अत्रैव पाठविरामो विधातव्यः। अग्रिमपङ्क्तेः व्याख्यानम् अग्रिमे पाठे करिष्यते। ओम शांति शांति शांति।